श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डं सर्गं 13 त्रयोदशः सर्गः विमानात्तु सुसंक्रम्य प्राकारं हरियूदपः हनुमान् वेगवानासीत् यथा विद्युद्गणान्तरे सम्परिक्रम्य हनुमान् रावणस्य निवेशनात् अदृष्ट्वा जानकीं सीताम् अब्रवीत् वचनं कपिः भूयिष्ठं लोलिता लङ्का रामस्य चरता प्रियं न हि पश्यामि वैदेहीं सीतां सर्वाङ्गशोभनां पल्वलानि तडाकानि सरांसि सरितस्तथा नद्योऽनुपवनान्ताश्च दुर्गाश्च धरणीधराः लोलिता वसुधा सर्वा न तु पश्यामि जानकीम् इह सम्पातिना सीता रावणस्य निवेशने आख्याता कृत्रराजेन न च पश्यामि तामहं किं नु सीता त वैदेही मैथिली जनकात्मजा उपतिष्ठेत विवशा रावणं दुष्टचारिणं क्षिप्रमुत्पततो मन्ये सीतामादाय रक्षसः बिप्यतो रामबाणानाम् अन्तरा पतिता भवेत् अथवा ह्रियमाणायाः पतिसिद्धनिषेविते मन्ये पतितमार्याया हृदयं प्रेक्ष्य सागरम् रावणस्योरुवेगेन भुजाभ्यां पीडितेन च तया मन्ये विशालाक्ष्या त्यक्तं जीवितमार्यया उपर्युपरि वा नूनं सागरं क्रमतस्तदा विवेष्टमाना पतिता समुद्रे जनकात्मजा अहो क्षुद्रेण वानेन रक्षन्ति शीलमात्मनः अबन्धुर्भक्षिता सीता रावणेन तपस्विनी अथवा राक्षसेन्द्रस्य पत्नीभिरसितेक्षणा अदुष्टादुष्टभावाभिर्भक्षिता सा भविष्यति सम्पूर्णचन्द्रप्रतिमं भस्मपत्रनिभेक्षणम् रामस्य ध्यायति वक्त्रं पञ्चत्वं कृपणागता हा रामलक्ष्मणेत्येवं हायोध्ये चेति मैथिली विलप्य बहुवैदेही न्यस्तदेहा भविष्यति अथवा निहिता मन्ये रावणस्य निवेशने नूनं लालप्यते सीता पञ्चरस्तेव शारिका जनकस्य सुधा सीता रामपत्नी सुमध्यमा कथमुत्पलभद्राक्षी रावणस्य वशं व्रजेत् विनष्टा वा प्रनष्टा वा मृता वा जनकात्मजा रामस्य प्रियभार्यस्य न निवेदयितुं क्षमं निवेद्यमाने दोषः स्यादनिवेदने कथं नु खलु कर्तव्यं विषमं प्रतिभाति मे अस्मिन्नेवं गते कार्ये प्राप्तकालं क्षमं च किं भवेदिति मतं भूयो हनुमान् प्रविचारयत् यदि सीतामदृष्ट्वाहं वानरेन्द्रपुरीमितः गमिष्यामि ततः को मे पुरुषार्थो भविष्यति ममेदं लङ्कनं व्यर्थं सागरस्य भविष्यति
प्रवेशश्चैव लङ्काया राक्षसानां च दर्शनं किं मां वक्ष्यति सुग्रीवो हरयो वा समागताः किष्किन्तां समनुप्राप्तौ तौ वा दशरथात्मजौ गत्वा तु यदि काकुत्स्थं वक्ष्यामि परमप्रियं न दृष्टेति मया सीता ततस्त्यक्ष्यति जीवितं परुषं दारुणं क्रूरं तीक्ष्णमिन्द्रियतापनं सीतानिमित्तं दुर्वाक्यं श्रुत्वा स न भविष्यति तं तु कृच्छ्रकदं दृष्ट्वा पञ्चत्वगदमानसं वृषानुरक्तो मेधावी न भविष्यति लक्ष्मणः विनष्टौ भ्रातरौ श्रुत्वा भरतोऽपि मरिष्यति भरतं च मृतं दृष्ट्वा शत्रुघ्नो न भविष्यति पुत्रान् मृतान् समीक्ष्यात् न भविष्यन्ति मातरः कौसल्या च सुमित्रा च कैकेयी च न संशयः कृतज्ञः सत्यसन्धश्च सुग्रीवः प्लवगाधिपः रामं तदागतं दृष्ट्वा ततस्त्यक्ष्यति जीवितं दुर्मना व्यदिता दीना निरानन्दा तपस्विनी पीडिता भर्तृशोकेन रुमात्यक्ष्यति जीवितं वालिजेन तु दुःखेन पीडिता शोककर्षिता पञ्चत्वं च गदेराज्ञी ताराभि न भविष्यति माता पितरोर्विनाशेन सुग्रीवव्यसनेन च कुमारोऽभ्यङ्गदकस्मात् धारयिष्यति जीवितं भर्तृजेन तु दुःखेन ह्यभिभूता वनौकसः शिरांस्यभिहनिष्यन्ति तैलैर्मुष्टिभिरेव च सान्त्वेनानुप्रदानेन मानेन च यशस्विना लालिता कपिराजेन प्राणां त्यक्ष्यन्ति वानराः न वनेषु न शैलेषु न निरोधेषु वा पुनः क्रीडामनुभविष्यन्ति समेत्य कपिकुञ्जराः सुपुत्रदाराः सामात्या भर्तृव्यसनपीडिताः शैलाग्रेप्यः पदिष्यन्ति समेत्य विषमेषु च विषमुद्बन्धनं वापि प्रवेशं ज्वलनस्य वा उपवासमतो शस्त्रं प्रचरिष्यन्ति वानराः घोरमारोदनं मन्ये गते मयि भविष्यति इक्ष्वाकुकुलनाशश्च नाशश्चैव वनौकसां सोऽहं नैव गमिष्यामि किष्किन्धां नगरीमितः न च शक्ष्याम्यहं द्रष्टुं सुग्रीवं मैथिलीं विना मय्यागच्छति चेहस्ते धर्मात्मानौ महारथौ आशयातौ दरिष्येते वानराश्च मनस्विनः हस्तादानो मुगादानो नियतो वृक्षमूलिकः वानप्रस्थो भविष्यामि ह्यदृष्ट्वा जनकात्मजां सागरानुपजे देशे बहुमूलफलोदके चितां कृत्वा प्रवेक्ष्यामि समिद्धमरणीसुतम् उपविष्टस्य वा सम्यक् लिङ्गिनं साधयिष्यतः शरीरं भक्षयिष्यन्ति
वायसाश्वापदानि च इदं महर्षिभिर्दृष्टं निर्यानमिति मे मतिः सम्यगापः प्रवेक्ष्यामि न चेत् पश्यामि जानकीं सुजातमूला सुभगा कीर्तिमाला यशस्विनी प्रभग्ना चिररात्रियं मम सीतामपश्यतः तापसो वा भविष्यामि नियतो वृक्षमूलिकः नेतः प्रतिगमिष्यामि तामदृष्ट्वा सिदेक्षणां यदीतः प्रतिगच्छामि सीतामनधिगम्यताम् अंगदः सहदैः सर्वैर्वानरैर्न भविष्यति विनाशे बहवो दोषा जीवन् भद्राणि पश्यति तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवति संगमः एवं बहुविधं दुःखं मनसा धारयन्मुहुः नाद्यगच्छत्तदा भारं शोकस्य कपिकुञ्जरः रावणं वा वदिष्यामि दशग्रीवं महाबलं काममस्तु हृता सीता प्रत्याचीर्णं भविष्यति अथ वैनं समुत्क्षिप्य उपर्युपरि सागरं रामायोपहरिष्यामि पशुं पशुपतेरिव इति चिन्तां समापन्नः सीतामनधिगम्यतां ध्यानशोकपरीतात्मा चिन्तयामास वानरः यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीं तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः सम्पाति वचनाच्चापि रामं यद्यानयाम्यहम् अपश्यन् राघवो भार्यां निर्दहेत् सर्ववानरान् इहैव नियताहारो वत्स्यामि नियतेन्द्रियः न मत्कृते विनश्येयुः सर्वे ते नरवानराः अशोकवनिका चेयं दृश्यते या महाद्रुमा इमामभिगमिष्यामि न हीयं विचिता मया वसून् रुद्रांस्तदादित्यान् अश्विनौ मरुतोऽपि च नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्धनः जित्वा तु राक्षसान् सर्वान् इक्ष्वाकुकुलनन्दिनीं सम्प्रदास्यामि रामाय यथा सिद्धिं तपस्विने सम्मुहूर्तमिव ध्यात्वा चिन्तावक्रतितेन्द्रियः उत तिष्ठन्महातेजा हनुमान् मारुतात्मजः 59th श्लोक मोक्षाब्धिरागम् नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्मै जनकात्मजायै नमोऽस्तु रुद्रेन्द्र यमानिलेभ्यः नमोऽस्तु चन्द्रार्क मरुद्गणेभ्यः सतेभ्यस्तु नमत्कृत्य सुग्रीवाय च मारुतिः दिशः सर्वाः समालोक्य यशोगवनिकां प्रति स गत्वा मनसा पूर्वम् अशोकवनिकां शुभाम् उत्तरं चिन्तयामास वानरो मारुतात्मजः ध्रुवं तु रक्षो बहुला भविष्यति वनाकुला अशोकवनिका पुण्या सर्वसंस्कारसंस्कृता रक्षिणश्चात्र विहिता नूनं रक्षन्ति पादपान् भगवानपि सर्वात्मा
नातिक्षोभं प्रवाति वै संक्षिप्तोऽयं मयात्मा च रामार्ते रावणस्य च सिद्धिं मे संवितास्यन्ति देवाः सर्षिगणास्त्विह ब्रह्मा स्वयंभूर्भगवान् देवाश्चैव दिशन्तु मे सिद्धिमग्निश्च वायुश्च पुरुहूदश्च वज्रभृत् वरुणः पाशहस्तश्च सोमादित्यौ तदैव च अश्विनौ च महात्मानौ मरुतः सर्व एव च सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः दास्यन्ति मम ये चान्ये ह्यदृष्टाः पदिगोचराः 68 and 69th श्लोका मोक्षाब्धिरागम् तदुन्नसं पाण्डुरदन्तमव्रणं शुचिस्मितं बद्मपलाशलोचनं द्रक्ष्ये ददार्या वदनं गदान्वहं प्रसन्नदाराधिपतुल्यदर्शनं शूद्रेण पापेन नृशंसकर्मणा सुदारुणा संकृत वेषधारिणा बलाभिभूता ह्यबला तवस्विनी कथं नु मे दृष्टि पदेत्यसा भवेत् इति श्रीमद् रामायणे सुन्दरकाण्डे 13 सर्गः।